वेद सारा श्री स्तवन गजू करुछो वश्यो वंदां पतिं पाप नाशं परेशं गजेंद्रस्य प्रोन्ते वसनां वरेण्यं जटा जूट मते स्फुरद गंगा बारी महेश

गणेशं कले नीलवर्णं घवेन्द्रादिरोटां गुणातीतरूपं भवं बाश्वरं भवाने कलत्रा शिवाकान्त शम्भो शशांकान्तमौले महेशाले चोटधारिं त्वमेको विश्वरूप प्रसीद प्रसीद निरीहा निरा मोकार ये पाल्यते न विश्व यते अत्र विश्व न भूमे न चापो न न वायु न चाकाशमास्ते न तंद्रा, न निंद्रा, न ग्रीष्मो न शीतं न देशो न न यश्यास्ति मूर्ते स्त्रीमूर्ते तमेडे अशं शाश्वतं कारणं कारणानां शिवं केवलम्बा काश का नाम तुरियांतम पारमांतहीनम प्रपदे परम पावनम गयतहीनम नमस्ते, नमस्ते नमस्ते विभो विश्व नमस्ते नमस्ते चिदानंद मुड़ते नमस्ते नमस्ते तपोयोगम्य नमस्ते नमस्ते स्मृतिज्ञानगम्य प्रभु शोलपाणे विभूमेश्वनाथ महादेवं शम्भो महेश त्रिनेत्र शिवाकान्त स्मरारे पुरारे त्वदन्यो वरेण्यो न मान्यो न धन्य शम्भो महेश करुणामयशूलपाणे गौरीपते पशुपते पशुपाशनाशे काशीपते करुणया जगदे तदे महंसिपासि निददासि महेश्वरोऽसि त्व च गवति देव भवा स्मरारे तैति जगन्मोडविश्वनाथ वै वैयेव गच्छति लयं जगदे तति लिंगात्मकं हरचराचर विश्वरूपे लिंगात्मकं हरचराचरमेशव रूपे नमस्ते अस्मि अपूर्वे कार्यक्रम